प्रातरग्निम् प्रातरिन्द्रगुम्हवामहे प्रातर्मित्रावरुणा प्रातरश्विना प्रातर्भगम् भूषणम् ब्रह्मनस्पतिम् प्रातः सोममुतरुद्रगुम्भुवेम प्रातर्जितम् भगमुद्रगुम्भुवेम वयम् पुत्रमदिते यो विधर्ता आद्यश्चित्यम् मन्यमानस्तुरश्चिद्राजाचित्यम् भगम् भक्षीत्याह भग प्रणेतर्भग सत्यराधो भगे वान्दियमुदवदन्नः भग प्रणोजन जगोभिरश्वैर्भग पर्भिर्नृवन्तः स्याम उदेदानीम् भगवन्तः स्यामोद प्रपित्व उत मध्ये अह्ना उदोदितामघवन् सूर्यस्य वयम् देवानागुम् सुमतौ स्याम भग एव भगवागुम् अस्तु देवास्तेन वयम् भगवन्तः स्याम तन्त्वा भग सर्वयुज्यो हविभिसनो भगपुर एता भवेह समध्वरा योषसो न मन्दधिक्रमे वशुचये पदाय अर्वाचीनम् वसुविदम् भगन्नो रथमिवाश्वा वाजिन आवहन्तु अश्वावतीर्गोमतीर्न कुशासो वीरवतीः सदमुच्छन्तु भद्राः घृतम् दुहाना विश्वतः प्रपीना यूयम् पात स्वस्तिभिः सदा नः यो माग्ने भागिनगुम् सन्तमथा भागम् चिकीर्षति अभागमग्ने तम् कुरु मामग्ने भागिनम् कु